प्रचोदयात्। देव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ पूर्णं ददाति ब्रह्मण उपहरते एकदैव यजमानाय तेजो ददाति। ॐ सदा नमो नमः। इन्द्राय महनीय गुणात्मने चक्रवर्तितनोजाय सार्वभौमाय मङ्गलम्। वेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्। विश्वामित्राय मिथिलानगरीपते पते भाग्यानां परिवाराय भव्यरूपाय मङ्गलम्। नारायण गुरुं जगदेकवीरं सर्वभक्तानुग्रहकारकं श्रीमन् इन्दिरा रमण गोविन्द गोविन्द। सुन्दरीकवरद। गोविन्द गोविन्द। ॐ देवदेवोत्तमा। देवता सार्वभौम ब्रह्माण्डनायक। परात्परपरवासुदेव भक्ताविष्टप्रदायक श्री वैकुण्ठनारायणाय नमः। ऋग्वेदप्रियस्वामिन् ऋग्वेदमवतारय। ॐ अग्निदेवं यज्ञस्य देवमृत्युं ब्रह्माण्डनायकस्य परात्परपरवासुदेवा भक्ताविष्टप्रदायक भक्तजनोद्धारक श्रीमन् जगत्कल्याणार्थमिदं श्रीमन्नः यजुर्वेदप्रियस्वामिन् यजुर्वेदमवतारय। कर्मणे। हरे ओं स्वामिनः अखिलाण्डकोटिब्रह्माण्डनायक अदाह पराव्यूहा विभवाहन्तर्यामि अर्चावतारि रूपिणं भगवन्तं श्रीनारायण अदाह सामवेद प्रियस्वामिन् सामवेदमवतारय। ॐ अग्नाय पुराणो व्यगातये निवासासस्य बर्हिः हरि ओं स्वस्ति। हरे ओं स्वस्तिमता श्रीमन्नारायण स्वामिनः शिखचक्रगदायुक्तानेन करुणाकरालोकबन्धुर्लोकनाथो श्रीनारायण स्वामिनः अतर्णवेद प्रियस्वामिन् अतर्णवेदमवतारय। ॐ शन्नो स्वस्तिं अखिलाण्डकोटिब्रह्माण्डनायकस्य परात्परपरवासुदेव श्रीमन्नारायण स्वामिनः मता उपनिषत् स्वामिन् उपनिषदमवतारय। ॐ नित्यग्रे नमः नारायणाय वसिष्ठात् ॐ नित्यनारायणं नारायणाय पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं वै नारायणस्याष्टाक्षरमनवचेरे अनवब्रह्मसर्वमायिरेति विन्दते प्राजापत्यं राजगौरवं ततो मृतत्वमश्नुते ततो मृतत्वमश्नुते य एवं वेद मनुष्यस्ते। स्वामिनः रामायण प्रियस्वामिन् रामायणम् अवतारय। ॐ पूर्वं रामतपोवनादिगमनं कृत्वा मुख्यं काञ्चनं।